मुदाकरेण पुस्तकं दधानमीशरूपिणम् तथा परेण मुद्रिकान्नमत्तमो विनाशिनीम् कुसुम्भवाससावृतम् विभूतिभासि फालकम् नताघनाशने रतम् नमामि शङ्करम् गुरुम् पराशरात्मजप्रियम् पवित्रितक्षमातलम् पुराणसारवेदिनम् सनन्दनादिसेवितम् प्रसन्नवक्त्रपङ्कजम् प्रपन्नलोकरक्षकम् प्रकाशिताद्वितीयतत्त्वमाश्रयामि देशिकम् सुधांशुशेखरार्चकम् सुधीन्द्रसेव्यपादुकम् सुतादिमोहनाशकम् सुशान्तिदान्तिदायकम् समस्तवेदपारगम् सहस्रसूर्यभासुरम् समाहिताखिलेन्द्रियम् सदा भजामि शङ्करम् यमीन्द्रचक्रवर्तिनैयमादियोगवेदिनम् यथार्थतत्त्वबोधकैयमान्तकात्मजार्चकम् यमेव मुक्तिकाङ्क्षया समाश्रयन्ति सज्जनाः नमाम्यहम् सदा गुरुम् तमेव शङ्कराभिधम् स्वबाल्य एव निर्भरय्य आत्मनो दयालुताम् दरिद्रविप्रमन्दिरे सुवर्णवृष्टिमानयन् प्रदर्श्य विस्मयाम्बुधौ न्यमज्जयत् समाञ्जनान् स एव शङ्करः सदा जगद्गुरुर्गतिर्मम यदीय पुण्यजन्मना प्रसिद्धिमापकालटे यदीय शिष्यताम् व्रजन् सतोटकोऽपि पप्रथे य एव सर्वदेहिनाम् विमुक्तिमार्गदर्शकः नराकृतिम् सदा शिवन्तमाश्रयामि सद्गुरुम् सनातनस्य वर्त्मनः सदैव पालनाय यः चतुर्दिशासु सन्मठान् चकार लोकविश्रुतान् विभाण्डकात्मजाश्रमादिषु स्थलेषु पावनान् तमेव लोकशङ्करम् नमामि शङ्करम् गुरुम् यदीयहस्तवारिजात सुप्रतिष्ठिता सती प्रसिद्धशृङ्गभूधरे सदा प्रशान्तिभासुरे स्वभक्तपालनव्रता विराजते हि शारदा स शङ्करः कृपानिधिः करोतु मामनेन सम् इमम् स्तवम् जगद्गुरोर्गुणानुवर्णनात्मकम् समादरेण यः पठेदनन्यभक्तिसंयुतः समाप्नुयात् समीहितम् मनो